भारतीय दिगंबर जैन त्रियोग आश्रम में विराजमान हैं मूलनायक श्री 1008 आदिनाथ भगवान की अति मनोज्ञ एवं अतिशयकारी प्रतिमा। माना जाता है कि भगवान की इस पुण्य छवि के दर्शन मात्र से ही भक्तों के सभी कष्ट दूर हो जाते हैं और उनकी सभी मनोकामनाएं पूर्ण हो जाती हैं। यहाँ आने वाले दर्शनार्थियों के ठहरने के लिए सभी सुविधाओं से युक्त आवास की उत्तम व्यवस्था है। परम पूज्य स्थविराचार्य श्री 108 संभव सागर जी गुरुदेव एवं परम पूज्य बालाचार्य श्री 108 मोक्ष सागर जी महाराज के पावन सानिध्य एवं परम पूज्य गणनी आरिका श्री 105 पुनीत चैतन्य मती माता जी के मंगल निर्देशन में यहाँ प्रतिदिन भक्तामर बीजाक्षर मंत्रों के साथ होने वाली भगवान की अभिषेक शांति धारा में आप भी सम्मिलित होकर अपना कल्याण करें। निवेदक श्री भारतीय दिगंबर जैन त्रियोग आश्रम कमेटी, अधिष्ठाता श्री प्रदीप भैया, अध्यक्ष श्री नरेंद्र कुमार जैन गुड़गांव, कोषाध्यक्ष श्री पदम सेठी ठाणे मुंबई। आं ह्रीं श्रीं क्लीं ऐं हरं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमरते भगवते श्रीमते पवित्रतर जलेनाभिषेक करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं हरं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमरते भगवते श्रीमते। ओम ह्रीं क्रोम अस्माकं शांतिधारा देखने वाले करने वाले सर्व भक्तजनानां मुनि हरिका श्रावक चतुर्थ संघस्य मम पापां खण्डै खण्डै जय जय the पच पच पाचय पाचय। ओम नमः रञ्जां ज्रीं श्रीं हं सं दं वपः क्षां श्रीं शुं श्रीं शं शं षा श्रीं रां ह्रीं ह्रूं ह्रीं ह्रीं रं रं रा द्रीं द्रां द्रीं द्रावय द्रावय नमर्ते भगवते श्रीमते ठा ठा अस्माकं सिद्धिरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कल्याणमस्तु स्वाहा। एवम् अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणं श्रीमद्भगवतरथ सर्वज्ञ परमेश्वरी परम पवित्रा नमो नमः। अस्माकं श्री शान्तिभट्टारक पादपद्म प्रसादात् सद्धर्म श्री बलाय आरोग्येश्वर अभिवृद्धिरस्तु शिष्य परिशिष्ट वर्ग प्रसिद्धन्तु न। ओम वृषभादय श्री वर्धमान पर्यंत। ओम नमो भगवते श्रीमती आदिनाथ श्रीमते श्री आदिनाथ पद्मप्रभु महावीर स्वामी पद्मप्रभु चतुर्थ तीर्थंकर जिनेन्द्राभ्यो नमो नमः। श्री ओम नमर्ते भगवते प्रश्न शुद्ध दिव्य जुमते श्री शांतिनाथ शांति कराय सर्व विघ्न अपनाशाय सर्व रोग अपमृत्यु नाशाय सर्व परग शुद्ध नाशाय सर्वारिष्ट शांति कराय। ओम ह्रां ह्रीं ह्रूं ह्रीं रं ह्रा अस्य औषा नमः सर्व सेवकानां मम सर्व विघ्न शांतिं गुरु गुरु तुष्टिं पुष्टिं गुरु गुरु स्वाहा। अस्माकमतिकामां रतिकामां बलिकामां प्रतपवैरां अग्निवैभयां सचतुर्विघ्नां सर्वसर्गां सजीवानन्दनां सृजनानन्दनां सर्वभव्यानन्दनां सर्वगोकुलानन्दनां सर्वराजानन्दनां सर्वग्रामनगरकेटकरोटमठपपतन्दुन्मुखशवानन्दनां सर्वानन्दनां यशुगं त्रिषु लोकेषु व्याधिव्यसनवर्जितम् अभयं क्षेम आरोग्यं सस्यरस्तु विद्यतेषु शान्तिरस्तु क्षेमस्तु जयोस्तु नितमारोग्यमस्तु अस्माकं तुष्टिरस्तु पुष्टिरस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलगत धनादि सदा सन्तु सद्धर्म श्री बलाय आरोग्येश्वर अभिवृद्धिरस्तु। ओम ह्रीं रमस्य औशानातिदय नमः सर्वशान्तिं तुष्टिं सर्वकार्यसिद्धिं च कुरु कुरु। ओम ह्रीं श्रीं पार्श्वनाथ दंड पद्माति सहित ठामलार्यं स्मास्मि स्मोस्मै स्मोस्मा कलिकुण्ड स्वामी नतुल बलवीर परकमाय अस्माकं सर्वसेवानपति आकांक्षा दीपा मणिक नीलम स्वराशा दुर्ग अशोक सर्वविघ्न शांततां जगदीश मधुर सर्व गुलाबचंद्र रंजन परिवार जितु राजेंद्र परिवार सरिता दिलीप परिवार विघ्न शांततां सरसंगीता दिलीप संगीता सुशील सुशील अनुराध परिवार विघ्न शांत बिना छिंदवाडाचा परिवार मकर अलकशमेचा परिवार रेणुका परिवार विघ्न शांततां प्रियंका प्रियंका सर्वविघ्न शांत प्रियंका गर्भरक्षां प्राप्त सोनिया गर्भरक्षां प्राप्त्यर्थं सर्वकार्यसिद्ध्यर्थं सर्वविघ्न निवारणं सर्वशान्तिं दुष्टं चिंटू यश परिवार सुनील विघ्न शांत मनोज परिवार संगीता विजय परिवार हीरो आनंद परिवार समर्थ वीरेंद्र परिवार महेंद्र ममता गुवाहाटी परिवार विघ्न शांततं सारिका संगीता सर्व आरोग्य प्राप्त सर्व विघ्न निवारणं सर्व कार्यसिद्ध्यर्थं प्रियंका सर्वविघ्न प्रीति गणेश परिवार विघ्न स्वप्न पांडे सर्व स्वप्न ज्ञानेश सोनम पुनम सर्व सरोजम पुनम सर्व भवन सर्वविघ्न शांत आदिश सर्वविघ्न शांततं सर्वविघ्न संतोष हेमा सर्व परिवार विघ्न शांततं सर्व कार्यसिद्धं साकिन्यादि भयशन गुरु गुरु आत्ममां तेजकर्षण संभव सागर पुनः आरोग्य प्राप्ततां आरोग्य प्राप्त सर्वविघ्न विनाशं साकिन्यादि भयशन गुरु गुरु आत्मविद्यां रक्ष रक्ष परविद्यां छिन्द छिन्द बिन्द बिन्द रों फट् स्वाहा। आं ह्रीं श्रीं श्रीमंसाणं अर्यन्ताणं नमसिदानं नमैर्याणं जानमलेशविषाणं नम जनान मय जनान परमय जनानं सवि जनानं अनंत जनान कोटि बीज बीजनं नम पादानुसायणं। नमसमिन सदानम स्वयं नाणपते विदान उद्यमदिनु विलोपदिनु मामृदशमन चौदशमन मठंगमानिमित कुशलाणं नमो वीटिपतान नमो बीजानन जानन पणसमनान मागागमन नमासु विसान डिटु विसानु गतवान् दितवान् दत्तवान् मतवान् गतवान् गुरुगुणानं नमो गौरपरकमणं गुरुगुणमम्बमेन नमः खिलोशेपतां जलोशेपतां विटसेपतानं नमो सविसेपतानं नमो बलिनो कायबलिनो खीरसविनशफिशवणं अरुशवणं अवणिसविणं अखिर्मानसानं नमो वटमानससिद्धधनं नमो भयोदो महदी महावीर वटमान बुधिऋषीणं ह्रां ह्रीं ह्रूं ह्रौं ह्रा अस्य प्रतिचक्रे फट्विचक्राय झ्रौं झ्रौं नमः स्वास्माकं सर्वशेखानं सचिन्टु सपरिवारस्य शान्त्यर्थं सर्वकार्यसिद्धर्थं ॐ ह्रां ह्रीं ह्रूं ह्रूं ह्रीं ह्रीं ह्रौं ह्रा अस्य समदर्शन ज्ञान ह्रीं नमः सदा स्वाहा। स्वप्नाय पाण्ड्यस्य परिवारस्य जिग्नद शान्त्यर्थं सर्वविघ्ननिवारणार्थं हरे राकेश बबी सर्व राकेश बबी यश पूर्वी सर्वविघ्नद शान्त्यर्थं ललिता स परिवारस्य पुष्पा शेट्टी स परिवारस्य विघ्नद शान्त्यर्थं सरिता शिरला किरण कुसुम स परिवारस्य विघ्नद शान्त्यर्थं सर्वविघ्ननिवारणार्थं सर्वकार्यसिद्ध्यर्थं अश्विना अंकितस्य सर्वविघ्नद शान्त्यर्थं सर्वमनोवाञ्छित कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं पायल दिमापुर स परिवारस्य महावीर दिमापुर स परिवारस्य सर्वविघ्नद शान्त्यर्थं सर्वकार्यसिद्ध रवि दिमापुर स परिवारस्य विघ्नद शान्त्यर्थं सर्वविघ्न निवारणार्थं सर्वशान्तिं तुष्टिं सर्वकार्यसिद्धिं च गुरु गुरु ओं ह्रीं श्रीं क्लीं श्री आदिनाथ जिनेन्द्राय नमो नमः। ओं श्री शान्तिनाथ जगत् शान्ति करे अस्माकं सर्वविघ्न शान्तिं गुरु गुरु। ओं ह्रीं अंसुया सर्वचक्र रोग निवारणं सर्वकार्यसिद्ध्यर्थं ओं ह्रीं श्री कमठोपजित श्री पार्श्वनाथ जिनेन्द्राय नमो नमः। ओं ह्रीं श्री चतुर्सिद्ध जिनेन्द्राय नमो नमः। सर्वदौलत सपरिवारस्य सर्वशान्तिं तुष्टिं सर्वकार्यसिद्धिं च गुरु गुरु स्वाहा। सम्पूजकानां प्रतिपालकानां यतीन्द्रसामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्र। आम ह्रीं ह्रूमाचार्य श्री समस्त बालाचार्य मुनि मोक्ष समस्त समस्त साधु संघ के चरणों में बारंबार नमस्कारो। जल बलादि अर्घ्यम निर्पामि ते स्वाहा। शेष हमें समझने की बात है कि जिस तरह से नारी के बिना घर की शोभा नहीं होती है और सील के बिना नारी की शोभा नहीं होती है, ऊपर शिखर पर ध्वजा कलश के बिना शिखर की शोभा नहीं होती है, मंदिर में मुहूर्त के बिना मंदिर की शोभा नहीं होती है, गुरु के बिना शिष्य की शोभा नहीं होती है, पानी के बिना तालाब की शोभा नहीं होती है, फल के बिना वृक्ष की शोभा नहीं होती है, वैसे ही आचार्य कहते हैं कि धर्मात्माओं के बिना धर्म की शोभा नहीं होती है। धर्मात्मा जीव आज देखने में आता है कि धर्मात्मा बहुत कम रहे, पर फिर भी आगम बोलता है कि यति ऋषि मुनि गण आदि हमेशा चतुर्थ काल था, अभी पंचम काल में भी अंत तक बना रहेगा, परंतु उनकी सुरक्षा करना हमारा कर्तव्य है। जैसे श्रावक अपने घर की सुरक्षा, अपने परिवार की सुरक्षा करते हैं, अपने शरीर की सुरक्षा करते हैं, अपने वैभव की सुरक्षा करते हैं, वैसे आज हमारा कर्तव्य है मुनि आरिका की विशेष सुरक्षा में हमारा विशेष उपयोग लगना चाहिए, हमारा तन मन वहीं उपयोग में जाना चाहिए, नहीं तो धर्मात्मा उस धर्म रहने वाला नहीं है। धर्मात्मा के बिना आज जो भी कुछ सुख शांति दिखती है तो हमारे यति मुनि ऋषि के वजह से, आज साधु संत की वजह से हमें कहीं सुख शांति व्रत नियम की भावना बन रही है। कुछ सुख शांति दिख रहा है वो किसकी वजह से? साधु संतों की वजह से दिख रहा है, क्योंकि साधु संत हमेशा अपने ध्यान अध्ययन में, मंत्र आराधना में, अपनी साधना में रहते हैं, इसलिए उनकी ऊर्जा से हमें भी कुछ संतोष और शांति सुख मिलता है। ध्यान रखना। हाँ, नहीं तो आज कहते हैं कि हम सुखी रहना चाहिए और धर्मात्माओं के हम धर्म गुरु की संगति नहीं करें तो हमारा ये सुख शांति मिलने वाला नहीं है।